श्रीमान् भद्रात्मको वीरभद्रो भद्रप्रदः शिवा। रौद्रो रुद्रात्मजो रुद्रमूर्ति रुद्रगणाग्रणी। बृहद्रूपो बृहत्तेजा बृहच्छक्तिर्बृहद्भुजा। बृहत्पराक्रमोपेतो बृहत्कीर्ति बृहत्क्रमः। ब्रह्मिष्णो ब्रह्म संस्तुत्यो ब्रह्मा ब्रह्मण रक्षका। ब्रह्मवेद्यो ब्रह्मभूतो ब्रह्माणि वन्नितो नति। दुष्टभीतिप्रदो दुष्टसंहर्ता दुष्टदूरगा। द्रष्टा स्रष्टा स्थितिकरो संहर्ता च तिरोधिकृत्। शिष्टसंरक्षक शिष्टकष्टनिर्वापणो महान्। विष्टपत्रय संव्याप्त भूरिस्वपराक्रमः। भद्रकाली प्राणनाथो भद्रकृद्भक्तवत्सला। निस्तुलो विस्तृताकारो विस्त्रोष्णो निर्मलान्तरः। शास्त्रा शास्त्रवज्ञजेयो शास्त्रस्थज्ञानवित्तमः। चण्डको दण्डसंयुक्तपाणिः खण्डितशात्रवः। वेदवेदान्ततत्त्वज्ञो वेदविद्भः समर्चिता। वेदात्मको विधानन्ददायको वेदसागर। शर्वाणी सजटोद्भूतं शर्ववाक्परिपालका। सर्वप्रमथसंवीत सर्वायुधलसत्करः। सर्वभीतिकृदाकार सर्वहृद्भयदस्वना। शर्वापकारिनिकर निष्पेषणपरायण। दंष्ट्राकराळवदनो दंष्ट्रोद्धृतमहीभरा। शिक्षिता किल गीर्वाणो दक्षद्वरदिदृक्षका। दक्षयज्ञोत्सवालोक नाकलोकप्रशक्षका। यज्ञसंभारसन्दोह संदाह्यानन्दबन्धुरा। भृगुस्मसृहरो पूषद भङ्गकरः प्रभु। दक्षप्रजापतिशिरोहार्य वारितसम्भ्रमा। श्रीकण्ठाज्ञासमासक्त मानसो प्रासयुक्करा। दक्षपत्नीस्तपप्रीतो दक्षिणामूर्तिरूपधृत्। सर्वं नायाभिसङ्गीता सर्वसच्चोपबृंहिता। सर्वैश्वर्यसमाश्लिष्टा शिष्टहृद्विष्टरो महा। शिवभक्तप्रियस्यैव संरक्षणपरायणा। त्रैलोक्यरक्षणो निद्रो भद्रदो हृदि मूर्तिमान्। शङ्करो नन्दिविनितः नन्दिकेश्वर संयुता। शिरोऽलङ्कृतपीयूष किरणः सर्वविच्छुचिः। कल्याणमूर्तिमान् कल्यो लोककल्याणकारण। गणाधिपगणाग्रट्यो गण्यो भास्वदनुग्रहः। यज्ञसंरक्षको यज्ञ। भागभाग्भाग्यदायकः अजशीर्षानुसन्धान दक्षसञ्जीवनो मृडः सर्वाभीष्टप्रद सर्वप्रजानन्दप्रदायका परञ्ज्योति परब्रह्मा परमात्मा व्ययोद्वया परञ्ज्योति परब्रह्मा परमात्मा व्ययोद्वयः। एवं श्री वीरभद्रस्य नाम्नामष्टोत्तरं शतं यः पठेद्भक्ति संयुक्त स्त्रिकालं नियमान्वितः आयुरारोग्यमैश्वर्यं विद्यां बुद्धिं श्रियं बलं इह लोकेऽखिलान् भोगान् पुत्रपौत्राभिसम्भवान् सम्प्राप्य ज्ञानभरितो भव्यतेजस्समनित्वः श्रीवीरभद्रकृपया शिवकैवल्यमश्नुते शिवकैवल्यमश्नुते। श्रीमान् भद्रात्मको वीरभद्रो भद्रप्रदः शिवा रौद्रो रुद्रात्मजो रुद्रमूर्ति रुद्रगणाग्रणी बृहद्रूपो बृहत्तेजा बृहच्छक्तिर्बृहद्भुजा बृहत्पराक्रमोपेतो बृहत्कीर्ति बृहत्क्रमः ब्रह्मिष्णो ब्रह्मसंस्तुत्यो ब्रह्मा ब्रह्मणरक्षका ब्रह्मवेद्यो ब्रह्मभूतो ब्रह्माणि वर्णितोन्नति दुष्टभीतिप्रदो दुष्टसंहर्ता दुष्टदूरगा द्रष्टा स्रष्टा स्थितिकरो संहर्ता च तिरोधिकृत् शिष्टसंरक्षक शिष्टकष्टनिर्वापणो महान् विष्टपत्रय संव्याप्त भूरिस्वपराक्रमः भद्रकाली प्राणनाथो भद्रकृद्भक्तवत्सला निस्तुलो विस्तृताकारो विस्त्रोष्णो निर्मलान्तरः शास्त्राशास्त्रवज्ञजेयो शास्त्रस्तज्ञानवित्तमः चण्डको दण्डसंयुक्तपाणिः खण्डितशात्रवः वेदवेदान्ततत्त्वज्ञो वेदविद्भः समर्चिता वेदात्मको विधानन्ददायको वेदसागर शर्वाणी सजटोद्भूतं सर्ववाक्परिपालका सर्वप्रमथसंवीत सर्वायुधलसत्करः सर्वभीतिकृदाकार सर्वहृद्भयदस्वना सर्वापकारिनिकर निष्पेषणपरायण दंष्ट्राकराळवदनो दंष्ट्रोद्धृतमहीभरा शिक्षिता किल गीर्वाणो दक्षद्वरदिदृक्षका दक्षयज्ञोत्सवालोक नाकलोकप्रशक्षका। यज्ञसम्भारसन्दोह सन्दाह्यानन्दबन्धुरा। भृगुश्मश्रुहरो पूषद भङ्गकरः प्रभु दक्ष प्रजापति शिरोहार्य वारित सम्भ्रमा। श्रीकण्ठाज्ञासमासक्त मानसो प्रासयुक्करा दक्षपत्नीस्तपप्रीतो दक्षिणामूर्तिरूपधृत्। सर्वं नायाभिसङ्गीता सर्वसच्चोपबृंहिता सर्वैश्वर्यसमाश्लिष्टा शिष्टहृद्विष्टरो महा। शिवभक्तप्रियस्यैव संरक्षणपरायणा त्रैलोक्यरक्षणो निद्रो भद्रदो हृदि मूर्तिमान्। शङ्करो नन्दिविनितः नन्दिकेश्वर संयुता शिरोऽलङ्कृतपीयूष किरणः सर्वविच्छुचिः। कल्याणमूर्तिमान् कल्यो लोककल्याणकारण गणाधिपगणाग्रट्यो गण्यो भास्वदनुग्रहः। यज्ञसंरक्षको यज्ञ भागभाग्भाग्यदायकः अजशीर्षानुसन्धान दक्षसञ्जीवनो मृडः। सर्वाभीष्टप्रद सर्वप्रजानन्दप्रदायका परञ्ज्योति परब्रह्मा परमात्मा व्ययोद्वया। परञ्ज्योति परब्रह्मा परमात्मा व्ययोद्वयः। एवं श्री वीरभद्रस्य नाम्नामष्टोत्तरं शतं यः पठेद्भक्तिसंयुक्त स्त्रिकालं नियमान्वितः। आयुरारोग्यमैश्वर्यं विद्यां बुद्धिं श्रियं बलं इह लोकेऽखिलान् भोगान् पुत्रपौत्राभिसम्भवान्। सम्प्राप्य ज्ञानभरितो भव्यतेजःसमनित्वः श्रीवीरभद्रकृपया शिवकैवल्यमश्नुते। शिवकैवल्यमश्नुते।